श्रीरामरक्षास्त्र अस्या श्रीरामक्षास्त्रोत्र अस्य श्री सी सीता देंता चंदा सीताशक्तिमा हनुमानीलक श्रीरामचन्द्रप्रीत्यर्थे श्रीरामरक्षास्तोत्रजपे विनियोगः ध्यानं ध्यायेदाजानुबाहुं ध्रुतशरधनुषं बद्धपद्मासनस्थं पीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूसीतामुखकमलमिलल्लोचनं नीरलाभम् नानालङ्कारदीप्तं ददतु मुरुजटामण्डलं रामचन्द्रम् स्तोत्रं चरितं रघुनाथस्य प्रविस्तरं। एकैकमक्षरं पुंसा महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामकुटमण्डितम् शाशितूनधनुर्बाणपानिं नक्तं चरान्तकं स्वलीलया जगद्रातुमाविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु फालं दशरदात्मजहं कौशल्येयो दृशौ पातु विश्वामित्रः प्रियस्रुति ग्राणं पातु मकत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्या पातु भुजौ भग्नेशकार्मुकं करौ सीतापतिः पातु हृदयं जामुदग्न्यजित् मध्यं पातु करध्वंसि नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटिं पातु शक्तिनिहनुमत्प्रभुम् उरु रघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतु कृत्पातु जङ्घे दशमुखान्तकः पादौ विभीषण श्रीदः पातु रामोऽखिलं वपुं एतां रामबलोपेतां रक्षां यः सुकृति पठेत् सचिरायुसुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिण छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति भद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापै भुक्तिं मुक्तिं च विन्दति जगज्जैत्रेकमन्त्रेण ना रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यदा स्वप्ने राम रक्षामि मां हरः तदा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामस्य कलापदाम् अभिरामस्त्रिलोकानां राम श्रीमानसः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णां जिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरदस्य भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठं सर्वधनुष्मतां रक्षः त्रायेतां नो रघुत्तमौ रघूत्तमौ आक्तशज्यधनुषा विशस्पृशावक्षया सुगणसङ्घिसङ्गिनौ संगी रक्षनाय मम रामलक्ष्मणाग्रतः पति सदैव गच्छतान् सन्नद्धः कवची खड्गी दरो युवा गच्छन्मनोरथान्नाश्च रामः पातु स लक्ष्मणः रामो दासरधि सूरो लक्ष्मणानुचरो बली काकुत्सः पुरुषः पूर्णकौसल्येयोरघोत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमानमप्रमेयपराक्रमः इत्येतानि जपे नित्यं मद्भक्तय श्रद्धयान्वितः अश्वमेदादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाम व्ययन ते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणानवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रियं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम रामं श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वम्ये रामचन्द्रो दयालु नान्यं जानेनैव जाने न जाने, जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतुर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनादं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानर्यूधमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य शाखां वन्दे वाल्मीकिकोकिलम् आपदाममपहर्तारं दातारं सर्वसंपदाम। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भज्जनं भव बीजानाम् अर्जनं सुखसम्पदाम् तज्जनं यमदूतानां राम रामेति गर्जनं रामो सदा विजयते रामं रमेशं भजे रामेनाभिहता निशाचरचमो रामाय तस्मै नमः रामन्नास्ति परायणं परतरं रामश्च दासोऽस्म्यहं रामे चित्तले सदा भवतमे भो राम मामुद्दरम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम सहस्रनामतत्तुल्यं वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने इति श्रीबुधकौशिकमुनिविरचितं श्रीरामरक्षास्तोत्रपवित्रमन्त्रपठनसपारायणसङ्कीर्तनं समर्पयामि